श्री यतिराजाय विवेकानंद सूरये सच्चित् सुख स्वरूपाय स्वामिने गुरु ब्रह्मा गुरु विष्णु गुरुदेवो महेश्वरः गुरु साक्षात् परम ब्रह्म तस्मै श्री गुरुवे नमः। इदं जातं ह्यः एकः द्वौ इत्यादौ समवायसम्बन्धेन नाम भेदसम्बन्धेन एकत्वविशिष्टे एकत्वप्रकारकः अन्वयबोधः न जायते। इदं एतावत्पर्यन्तं सर्वैः गृहीतमस्ति? आं महोदय, गृहीतम्। अग्रे गच्छामः। एवम् उद्देश्य तावच्छेदक विधेयोः ऐक्ये एकः द्वौ इत्यादि वाक्यात् एकत्वद्वित्वाद्यवच्छिन्ने एकत्वद्वित्वादीनां भेदान्वयबोधानुदयात् एकत्वत्वद्वित्वत्वाद्यवच्छिन्न समवाय संबंधावच्छिन्न प्रकारता निरूपित विशेष्यता निरूपित समवायादि संसर्गावच्छिन्न अवच्छेदकताकत्वादि संबंधेन शाब्द बुद्धो एकत्वत्वादि भेदस्य हेतुत्वांतर कल्पनम अनादेयम्। पंक्ति अर्थः गृहीतः खलु? एकत्व द्वित्वाद्यवच्छिन्न सा पंक्तिः एकवारम् उच्यते। एवं एकः इति वाक्यं प्रयुक्तं तत्र एकत्वं विधेयं सुभक्त्युपस्थापितम् एकत्वं विधेयम् एकत्वमेव उद्देश्यतावच्छेदकम् प्रकृत एक इति पदं तत्र प्रकृत्यापि एकत्वत्वविशिष्टः उपस्थाप्यते। तच्च एकत्वत्वं समवायसम्बन्धेन एकस्मिन् भासते। एवं खलु? एक इति पदं यथा घटपदं घटपदेन घटत्वविशिष्टः उपस्थाप्यते, एवमेव एकपदेन एकत्वत्वविशिष्टः उपस्थाप्यते। सर्वदा पदं प्रवृत्तिनिमित्त विशिष्टमेव अर्थम् उपस्थापयति। क्वचिदेव व्यभिचारः दृश्यते, अन्यथा तु स्वप्रवृत्तिनिमित्तविशिष्टमेव अर्थम् उपस्थापयति। तर्हि घटपदं घटत्वविशिष्टमेव अर्थम् उपस्थापयति। तर्हि घटत्वस्य घटस्य च समवायसम्बन्धः तत्र उपस्थितो भासते। एवमेव एक इति पदेन एकत्वत्वविशिष्टः एकः उपस्थाप्यते। एवं खलु? एकत्वत्वविशिष्टः एकः उत एकत्वविशिष्टः एकः? अशुद्धम् उक्तम्। एकत्वविशिष्टः एकः, एकत्वत्वं न, आमाम् एकत्वविशिष्टः एकः उपस्थाप्यते एक इति पदेन। आमाम् तर्हि एकपदस्य शक्तिः एकत्वविशिष्टे, तर्हि एकत्वविशिष्टः उपस्थाप्यते। तत्र च एकत्वस्य एकस्य च समवायः सम्बन्धः। आमाम् एकः द्रव्यम् एकत्वं संख्या। आम् एवं खलु? एकत्वं संख्या, एकः द्रव्यं, तर्हि द्रव्यस्य संख्यायाश्च समवायसम्बन्धः भासते।
पुनः स्वविभक्त्यापि एकत्वं संख्यारूपं तत्र उपस्थाप्यते। आम् तत्र संख्यायाः स्थले एव एवं दृश्यते, अन्यथा सर्वत्रापि विभक्त्यर्थः विशेष्यविधिया एव भासते। सुबर्थः यो यः भवति स सर्वोऽपि प्रकृत्यर्थविशेष्यविधया भासते। संख्या इव तादृशी या प्रकृत्यर्थस्य प्रकारविधया भासते। तण्डुलं तण्डुलम् आनय, तण्डुलं पचति इत्यत्र तण्डुलपदार्थः तण्डुलः, सः कर्मत्वे द्वितीयार्थे कर्मत्वे प्रकारविधे अन्वेति, कर्मत्वं धात्वरथे अन्वेति, अन्येषां विभक्त्यर्थानां विशेष्यविधया एव भानम्। अत्र संख्या तु प्रकारविधया भासते। अतः इदं गृहीतम्। आम् तर्हि पश्यतु, एतैः उभयं प्रयोगं स्वीकृत्य लिखितमस्ति। एकः इति प्रयोगः, द्वौ इति प्रयोगः। द्वौ इत्यत्र द्विपदस्य उद्देश्यता प्रवृत्तिनिमित्तं भवति द्वित्वं, द्विवचनोपस्थापितं च द्वित्वं, तयोश्च समवायसम्बन्धः। उद्देश्यतावच्छेदकस्य विशेष्येण सह समवायसम्बन्धः, विधेयस्यापि समवायसम्बन्धः। अतः प्रकारता समवायसम्बन्धावच्छिन्ना, तर्हि समवायसम्बन्धावच्छिन्न प्रकारता निरूपित विशेष्यता एकस्मिन् विशेष्यता निरूपित अवच्छेदकता एकत्वे, सा च अवच्छेदकता अपि समवायसम्बन्धावच्छिन्ना। इदं गृहीतं भवद्भिः? आमां गृहीतम्। अवच्छेदकता कथं समवायसम्बन्धावच्छिन्ना इदं गृहीतम्? पुनः एकवारं कथयतु। अवच्छेदकतायाः समवायसम्बन्धः इति स्वीक्रियते। कुतः? एवं सामान्यतः भवति, नियामकः यः सम्बन्धः, सः सम्बन्धः सर्वत्र तत्र तस्य अवच्छेदको भवति। यथा अत्र प्रकृते दर्शयामि उदाहरणम्। एकत्वं वर्तते, तदेकत्वं समवायेन स्थित्वा, एकस्मिन् समवायेन स्थित्वा अवच्छेदकं भवति। अतः एकत्वनिष्ठाया अवच्छेदकता सा समवायसम्बन्धावच्छिन्ना। परामर्शः समवायेन स्थित्वा समवायेन अनुमितिं जनयति। एवमस्ति न वा? परामर्शः समवायसम्बन्धेन आत्मनि स्थित्वा समवायेन अनुमितिं जनयति। तर्हि परामर्शनिष्ठाया कारणता तस्याः अवच्छेदकः समवायसम्बन्धः। आम् तर्हि अत्रापि एकत्वस्य विशेष्यतावच्छेदकता अस्ति, सा समवायसम्बन्धावच्छिन्ना। आम् एकत्वत्व द्वित्वाद्यवच्छिन्न। अत्र एकत्वत्वम् इति अस्ति खलु, तत् प्रकारतावच्छेदकम् एकत्वत्वम्। प्रकारतावच्छेदकं नाम सुविभक्त्या एकत्वमेव उपस्थाप्यते, तु एकम्। अतः तत्र प्रकारतावच्छेदकम् एकत्वत्वम्। एक इति पदेन तु एकत्वविशिष्टम् उपस्थाप्यते, अतः विशेष्यतावच्छेदकम् एकत्वम्। इदं गृहीतम्? आम् महोदय। एकत्वत्व द्वित्वत्वाद्यवच्छिन्न समवायादि संबंधावच्छिन्न प्रकारता। तादृश प्रकारता निरूपित विशेष्यता निरूपित प्रकारता निरूपित विशेष्यता एकनिष्ठा अथवा द्वयोर्निष्ठा,
विशेषता निरूपित समवायादि संबंधावच्छ समवाय संबंधावच्छिन्न अवच्छेदकता। शुद्धं प्रतिभाति अत्र प्रकारता निरूपित विशेषता निरूपित समवाय संसर्गावच्छिन्न अवच्छेदकतावच्छेदकत्वादि संबंधेन। भवतामेव पाठः अस्ति वा भवतां पुस्तकेषु अवच्छेदकतावच्छेदकत्व संबंधेन? आम् तदेव आम् अस्ति। तथैव अस्ति। किं पुस्तकं भवतां तर्हि समीपे? अत्र तु अत्रापि पाठस्य एवमेव, किन्तु प्रकृते अपेक्षा नास्ति। अवच्छेदकतावच्छेदकत्वपर्यन्तं गन्तुम् अपेक्षा नास्ति। अवच्छेदकता सम्बन्धेन इत्येव पाठः सम्यक्। किन्तु यदि प्रकृत्यर्थः प्रत्ययार्थः अस्ति एकत्वं, प्रकृत्यर्थः अस्ति एकः, तर्हि प्रकारतावच्छेदकम् एकत्वत्वं भविष्यति। तर्हि प्रकृत्यर्थे अपि एकत्वत्वपर्यन्तं गन्तव्यं भविष्यति। न अपेक्षा न, यदि पूर्वरीत्या यदि चिन्तयामः, यथा दण्डवान् दण्डवान् इत्यत्र तादृशं तर्हि यत्र एवं स्यात्, यत्र हा, एकविशिष्टः इति प्रकृत्यर्थः भवेत्, हा। तादृशस्थले एवं भवेत्। मन्ये तदर्थमेव तथा वदति। तदेव यतोहि इतोपि एकत्वस्य भेदः एकत्वे तु अस्त्येव। तर्हि यदि विशेषतावच्छेदकतापर्यन्तमेव गमिष्यामः तदा तु तद्धर्मभेदः अस्ति। तर्हि तु शाब्दबोधः स्यात्। एवम् एवं तादृशस्थलानुरोधेनैव वक्तव्यम्। अत्र तु तादृश विशेषतावच्छेदकता एकत्वे, एवञ्च प्रकारता निरूपित विशेषता निरूपित समवाय संबंधावच्छिन्न अवच्छेदकता संबंधेन शाब्दबुद्धौ एकत्वादि भेदस्य कारणत्वम्। तर्हि अत्र एकत्वभेदः एकत्वे नास्ति इति कृत्वा अत्र शाब्दबोधः न जायते। भवान् वदति तद्रीत्या अत्रैव अवच्छेदकता एकत्वत्वे, अस्मिन्नेव स्थले अवच्छेदकता एकत्वत्वे इति भवान् वदति वा? एकः द्वौ इत्यत्र अवच्छेदकता न यतो यत्र एकत्वत्वस्य भानं नास्ति। तत्तु सत्यं, तत्तु नास्ति। नास्ति, किन्तु यदि प्रकृत्यर्थः एकत्ववान् एवं स्यात्, संख्यापि गुणः सा च स्वरूपता न भासते, एकत्वत्वेनैव भासते। तस्मात् एकपदेनापि यदि एकत्वविशिष्ट एकस्य भानम् इति यदि स्यात्, तर्हि एकत्वत्वपर्यन्तम् अनुधावनं कर्तव्यम्। क्षणमेकं, मन्निकटे पुस्तकान्तरमस्ति, तत् पश्यामि। किं पुस्तकमस्ति भवतां समीपे? मन्निकटे काञ्च्यां मुद्रितम् अतिप्राचीनमेकं पुस्तकमस्ति, सुदर्शनाचार्येण अनन्ताचार्येण केनचित् प्रकाशितं, मूलमात्रम्। पुनः लकारार्थप्रकरणस्य पुस्तकं प्राप्तं वा? तत् पुस्तकं प्राप्तं मया। तत् प्रेषणीयं खलु? प्रेषयामि अहं। तत् पुस्तकं प्राप्तं, किन्तु उज्जयिन्याम् अस्ति, अत्र यत्र अहमस्मि तत्र नास्ति। अहं यथा कालं प्रेषयन्तु, चिन्ता नास्ति। एवमेव पाठः अस्ति, अवच्छेदकतावच्छेदकत्वसम्बन्धेन इत्येव अस्ति।
तर्हि तथैव स्वीकर्तव्यम् एकत्वं संख्यारूपं तच्च एकत्वत्वेन भासते अतः अत्र शाब्दबोधः एकत्वत्वे जायेत तस्मात् इदं तत्र छात्रैः गृहीतम् एकत्वत्वस्य भेदः नास्ति। एकत्वत्वस्य भेदः नास्ति इति कृत्वा अयं प्रयोगः वारयितुं शक्यते शक्यते, किन्तु अधुना या नूतनकार्यकारणभावः स्वीकृतः तेन कथं वारणं? तद्धर्मान्यवृत्तिविषयता सम्बन्धेन शाब्दबोधं प्रति तद्धर्मान्यवृत्ति अत्र तद्धर्मे। तद्धर्मपदेन एकत्वत्वं गृहीतं चेत् तद्धर्मान्यवृत्तिविषयता इत्युक्तौ एकत्वत्व निष्ठविषयता तद्धर्मान्यत् एकत्वत्वं न भवति अतः तन्निष्ठविषयता सम्बन्धेन अत्र ज्ञानं न उत्पद्यते अतः तद्धर्मभेदः अत्र नापेक्षितः भवद्भिः गृहीतम् गृहीतं मया गृहीतम्। एकत्वत्व द्वित्वत्वाद्यवच्छिन्न समवायादि संबंधावच्छिन्न प्रकारता निरूपित विशेष्यता निरूपित समवायादि संसर्गावच्छिन्न अवच्छेदकत्वादि संबंधेन शाब्दबुद्धौ एकत्वत्वादि भेदस्य सही कथा भवद्भिः गृहीतं न गृहीतं चेत् पृच्छन्तु। आम् अस्माभिः एकवारं पुनः कथयतु तत् अन्तिमं यत् अस्ति तद्धर्मान्यवृत्तिविषयता सम्बन्धेन यत् हेतुता उक्ता एवमस्ति पूर्वं यथा कार्यकारणभावः कल्पिताः खलु भवद्भिः भिन्ना भिन्नाः तद्वत् अत्रापि कश्चित् कार्यकारणभावः स्वीकर्तव्यः खलु आम् आम् नाम कः कार्यकारणभावः स्वीकर्तव्यः भवति भवता एकत्वत्वावच्छिन्न समवाय संबंधावच्छिन्न प्रकारता भवता अभेद संबंधस्थले शाब्दबोधः कल्पितः द्रव्यं घट इत्यत्र तदनुरोधेन कश्चित् कार्यकारणभावः कल्पितः अभेद संबंधमादाय कथं कल्पितः भवता तद्धर्मनिष्ठ अभेद संबंधावच्छिन्न तद्धर्मनिष्ठ अवच्छेदकता निरूपित अभेद संबंधावच्छिन्न प्रकारता निरूपित विशेष्यता निरूपित अवच्छेदकता संबंधेन शाब्दबुद्धिं प्रति तद्धर्मभेदः कारणम् स्मर्यते वा आम् स्मर्यते द्रव्यं घटः इत्यत्र शाब्दबोधम् उपपादयितुं घटो घटः इत्यत्र शाब्दबोधं वारयितुं च भवता अयं कार्यकारणभावः कल्पितः आसीत् तद्धर्मनिष्ठ अवच्छेदकता निरूपित समवाय संबंधावच्छिन्न प्रकारता निरूपित विशेष्यता निरूपित अवच्छेदकता संबंधेन शाब्दबुद्धित्वावच्छिन्नं प्रति तद्धर्मभेदः कारणम् इति कार्यकारणभावः कल्पितः तेन ततः परम् अन्येपि ततः परं भिन्ना भिन्ना सः घटः घट इत्यत्र भिन्ना भिन्ना कार्यकारणभावः भवता कल्पिताः किन्तु ते सर्वेपि अभेद सम्बन्धमादाय तर्हि प्रकृतेपि एकः इति वाक्यात् यथा घटो घट इति इत्यत्र शाब्दबोधः वारितः एकत्वत्वविशिष्टे घटो घट इत्यत्र घटत्वावच्छिन्ने घटत्वप्रकारकः अभेद संबंध अभेदान्वयावगाही बोधः वारितः तथैव प्रकृतेपि भेद संबंधेन एकत्व विशिष्टे एकत्व प्रकारकः बोधः वारणीयः तर्हि भवतापि अत्र पुनः पृथक् कार्यकारणभावः कल्पनीयः स च अभेद संबंधेन कार्यकारणभावः कल्पितः भवता अभेद संबंध भेदतः कार्यकारणभावः तत्र आसीत् प्रकारतावच्छेदक संबन्धः अभेद संबन्धः आसीत् प्रकृते यदि अयं शाब्दबोधः वारणीयः तर्हि भवता किं कर्तव्यं किं कल्पनीयं भवति इदं कल्पनीयं भवति भवता एकत्वत्वावच्छिन्न समवाय संबंधावच्छिन्न प्रकारता निरूपित विशेष्यता निरूपित समवाय संसर्गावच्छिन्न अवच्छेदकतावच्छेदकत्व संबंधेन शाब्दबुद्धिं प्रति एकत्वत्व भेदः कारणम् इति कार्यकारणभावः कल्पनीयः आम् गृहीतम् एवं खलु आम् सः
यद्यपि समान प्रतिभाति घटो घट इत्यत्र दोषं वारयितुं यः कार्यकारणभावः कल्पितः सः एतत् तुल्ये भाति, किन्तु तत्र अभेदसम्बन्धः घटितः वर्तते। अत्र तु भेदसम्बन्धं समवायसम्बन्धमादाय वदति, तर्हि अत्र पृथक् कार्यकारणभावः कल्पनीयः भवति भवता। कौन है? एवञ्च एतादृश पृथक् भवता कार्यकारणभावः कल्पनीयो भवति, तस्य अपेक्षा नास्ति। अस्माभिः यदुक्तं तद्धर्मान्यवृत्तिविषयता सम्बन्धेन शाब्दबुद्धित्वावच्छिन्नं प्रति तद्धर्मभेदः कारणं, शाब्दबुद्धि मास्तु ज्ञानं प्रति तद्धर्मभेदः कारणम् इति यः कार्यकारणभावः मया प्रदर्शितः तेनैव प्रकृतेऽपि वारणं भवति। तद्धर्मपदेन एकत्वत्वस्य ग्रहणे तद्धर्मान्यः पुनः एकत्वत्वरूपधर्मः प्रकृतेन भवति। अतः तद्धर्मान्यवृत्तिविषयता सम्बन्धेन ज्ञानम् अत्र नोत्पद्यते, एकत्वत्वेनोत्पद्यते। अतः व्यापकस्य अत्र अभावात् व्याप्यमपि न जायते। आमाम्। सौरभेण गृहीतम्? आं महोदय गृहीतम्। एकत्वत्व द्वित्वाद्यवच्छिन्न समवादि संबंधावच्छिन्न प्रकारता निरूपित विशेष्यता निरूपित समवायादि संसर्गावच्छिन्न अवच्छेदकतावच्छेदकत्वादि संबंधेन शाब्दबुद्धौ एकत्वत्वादि भेदस्य। एवं कर्म गच्छति इत्यादौ च कर्मत्वत्वाद्यवच्छिन्ने आधेयता संबंधेन तद्वतः अन्वयबोध वारणाय कथं प्रयोगान् चित्वा आनयन्ति। कर्म गच्छति इति प्रयोगः, ग्रामं गच्छति इति प्रयोगः वर्तते। तत्र प्रकृत्यर्थः ग्रामः, एवं द्वितीयार्थः कर्मत्वम्। तर्हि ग्रामत्वावच्छिन्नः ग्रामः आधेयता संबंधेन कर्मत्वावच्छिन्ने अन्वेति, एवं खलु? मतानुसारं कर्मत्वत्वावच्छिन्ने, यतोहि कर्मत्वं द्वितीयार्थः, न्यायनये तु कर्मत्वं द्वितीयार्थः। तर्हि ग्रामत्वावच्छिन्नस्य कर्मत्वत्वावच्छिन्ने आधेयता सम्बन्धेन अन्वयः। छात्रे गृहीतम्? आम्। तर्हि यथा ग्रामं गच्छति इत्यत्र ग्रामपदार्थस्य प्रकृत्यर्थस्य आधेयता सम्बन्धेन प्रत्ययार्थे कर्मत्वे अन्वयः, एवमेव यदि कर्म गच्छति इति प्रयोगः, तर्हि प्रकृत्यर्थः कर्म कर्मत्वविशिष्टः, तस्य पुनः कर्मत्वे आधेयता सम्बन्धेन अन्वयो भवेत्। आधेयता सम्बन्धश्च भेदसम्बन्धः, एवं खलु? आम्। अत्र कर्म ग्रामे एव भवतु, ग्राम एव कर्मत्वेन भातः। ग्रामं गच्छति इति वत् ग्रामः कर्म गमनक्रियायां तस्य कर्मत्वेन भानम्, अतः तद्बोधयिष्यः कर्म गच्छति। चैत्रः कुत्र गच्छति? चैत्रः कं गच्छति इत्युक्तौ चैत्रः कर्म गच्छति। चैत्रः ग्रामं गच्छति इति बुबोधयिषया चैत्रः कर्म गच्छति इति प्रयोगः कृतः। तर्हि कर्म गच्छति इत्यादौ च कर्मत्वत्वाद्यवच्छिन्ने आधेयता संबंधेन तद्वतः नाम कर्मत्ववतः कर्मणः अन्वयबोधवारणाय कर्मत्वत्वाद्यवच्छिन्न अवच्छेदकताक आधेयता संबंधावच्छिन्न प्रकारता निरूपित धर्मितावच्छेदकता संबंधेन शाब्दबोधे कर्मत्वत्वादि भेदस्य हेतुत्वांतर कल्पनम अनादेयम् इत्यन्वयः। इदं गृहीतं सर्वैः?
पङ्क्त्यर्थं किञ्चित् विवृणोतु समन्वयं कृत्वा तर्हि ज्ञायते। हाँ हाँ कर्म गच्छति अत्र भवान् इदम् एकत्र शाब्दबोधं दर्शयति वा तण्डुलं पचति इत्यत्र कथं शाब्दबोधः नाम यथा पूर्वं समवायसम्बन्धावच्छिन्न तद्वद् वक्तव्यं। तद्वद् न तण्डुलत्व सामान्यं कस्य कस्य कः अर्थः कुत्र अन्वयः तण्डुलपदात् तण्डुलत्वविशिष्टतण्डुलस्य उपस्थितिर्भवति कर्मणः अं पदस्य कर्मत्वम् अर्थः तर्हि तण्डुलपदस्य कर्मत्वे अन्वयः भवति कर्मत्वस्य च पच धातौ अन्वयः धात्वर्थे धातोश्च प्रत्यये धात्वर्थी अन्वयः धात्वर्थस्य प्रत्यये प्रत्ययार्थे प्रत्यार्थे अन्वयः प्रत्ययार्थस्य यदि प्रथमान्तपदमस्ति चेत् प्रथमान्तार्थे आम् तर्हि तण्डुलपदार्थस्य कुत्र अन्वयः कृतः भवता कर्मत्वे कर्मत्वे तर्हि केन सम्बन्धेन अन्वयः कृतः आधेयता सम्बन्धेन आदेशसम्बन्धेन कुतः तण्डुलम् आधेयः अधिकरणं कर्मत्वं भवति अतः तण्डुलस्य आधेयता सम्बन्धेन कर्मत्वे अन्वयः सम्यक् विपरीतमिति वेद तण्डुलस्तु स्थाल्यां तिष्ठति तण्डुलस्तु स्थाने तिष्ठति कर्मत्वे तिष्ठति वा सौरभ आं महोदय। इदं जानन्ति चेत् अत्र पदार्थः ज्ञायते भवता पङ्क्त्यर्थः ज्ञायते तण्डुलस्य कुत्र अन्वयः केन सम्बन्धेन अन्वयः वदतु भवान् अन्येपि चिन्तयन्तु अहं पृच्छामि किं जातम् कर्मत्व अन्वयः परन्तु सम्बन्धः एवमस्ति तण्डुलं कर्म यद् द्वितीयान्तं पदेन उपस्थाप्यते तत् कर्म भवति इदं ज्ञायते भवता आम् सर्वैः ज्ञायते खलु आम् द्वितीयान्तं कर्म तृतीयान्तं करणं चतुर्थ्यन्तं सम्प्रदानम् इति सामान्यः विषयः अस्ति भवन्तः जानन्ति एव तर्हि तण्डुलं तण्डुलः द्वितीयान्तपदेन उपस्थाप्यते तण्डुलं पचति इत्यत्र द्वितीयान्तं पदं तण्डुलम् इति पदं तेन उपस्थाप्यते तण्डुलः अतः सः पदार्थः भवति कर्म पचनरूपाया क्रिया तस्याः क्रियायाः कर्म भवति एवं खलु आम् तर्हि यत् कर्म भवति तदुपरि कर्मत्वं तिष्ठति कर्मणि कर्मत्वं तर्हि यथा
भूतले घटः तिष्ठति तर्हि घटस्य भूतलेन सह संयोगसम्बन्धः अधिकरणत्वं सम्बन्धः एवमेव एवमेव भूतलस्य घटेन सह विपरीतं पश्यामः भूतलस्य घटेन सह सम्बन्धश्चेत् आधेयता सम्बन्धः उच्यते अधिकरणस्य आधेयेन सह आधेयता सम्बन्धः घटस्य घटत्वेन सह आधेयता सम्बन्धः आम् आम् एवमेव मया विपरीतम् उक्तम् भवता विपरीतम् उक्तम् एवञ्च कर्मणः कर्मत्वेन सह आधेयता सम्बन्धः यतोहि आधेयं भवति कर्मत्वम् आम् आम् तर्हि तस्मात् तण्डुलस्य कर्मणः आधेयता सम्बन्धेन कर्मत्वे अन्वयो भवति इदानीं स एव तण्डुलपदार्थः केनचित् बुबोधैषितः कर्मत्वेन रूपेण सः पदं कथं प्रयुङ्क्ते कर्म गच्छति इति वदति कर्म पचति अत्र भट्टाचार्येण कर्म गच्छति इति उक्तं कश्चित् कर्म पचति इति वदति तर्हि तत्र प्रकृत्यर्थस्य कर्मणः प्रकृति कर्मपदं कर्मपदेन कर्म उपस्थाप्यते तस्य प्रत्ययार्थे कर्मत्वे अन्वयः कर्तव्यः कर्तव्यो न वा आम् तर्हि प्रकृत्यर्थस्य कर्मणः कर्मत्वे प्रत्ययार्थे अन्वयः आधेयता सम्बन्धेन किन्तु अत्र कः क्लेशः यत्र अन्वयः क्रियते तत् कर्मत्वं कर्मत्वत्वविशिष्टम् यस्य अन्वयः क्रियते सोऽपि कर्मत्वविशिष्टः एवञ्च अत्र किं जातं कर्मत्वत्वाद्यवच्छिन्ने आधेयता सम्बन्धेन तद्वतः अन्वयबोधवारणाय कर्मत्वत्ववतः अन्वयबोधवारणाय कर्मत्वत्वावच्छिन्न अवच्छेदकताक आधेयता संबंधावच्छिन्न प्रकारता निरूपित धर्मितावच्छेदकता संबंधेन शाब्दबोधे कर्मत्वत्वादि भेदस्य कारणत्वं कल्पनीयम् भवता पूर्वोक्तरीत्या यः कार्यकारणभावः कल्पितः आसीत् खलु सर्वत्र द्रव्यं घट इत्यत्र बोधम् उपपादयितुं घटो घट इत्यत्र च बोधं वारयितुं भवता कश्चित् कार्यकारणभावः कल्पितः तर्हि तद्रीत्या यदि एकैकस्मिन् स्थले पृथक् पृथक् कार्यकारणभावं कल्पयामश्चेत् यथा एकः इत्यत्र समवायसम्बन्धघटितः पृथक् कार्यकारणभावः एवमेव अत्र आधेयता सम्बन्धघटितः पृथक् कार्यकारणभावः कल्पनीयः इति कृत्वा गौरवं भवति तदपेक्षया यतः प्राग् वस्तुतस्तु ग्रन्थेन उक्तं तद्धर्मान्यवृत्तिविषयता सम्बन्धेन शाब्दबुद्धित्वावच्छिन्नं प्रति तद्धर्मभेदः कारणम् इति कल्प्यते मया पुनः पुनः शुद्धमेव उच्यते तद्धर्मान्यवृत्तिविषयता सम्बन्धेन ज्ञानं प्रति पंक्तौ ज्ञानपदमस्ति मम मुखात् शाब्दबोधः इति आयाति तद्धर्मान्यवृत्तिविषयता सम्बन्धेन ज्ञानं प्रति तद्धर्मभेदः कारणम् इति कार्यकारणभावः यदि कल्प्यते तर्हि तेनैव अत्रापि वारणं सम्भवति गृहीतम् आम् समानम् सर्वत्र भेदः केवलं सम्बन्धमादाय भेदः अन्यत् सर्वं समानम् एवं कर्म गच्छति इत्यादौ च कर्मत्वत्वाद्यवच्छिन्ने आधेयता सम्बन्धेन तद्वतः अन्वयबोधवारणाय कर्मत्वत्ववतः अन्वयबोधवारणाय कर्मत्वत्वाद्यवच्छिन्न अवच्छेदकताक आधेयता सम्बन्धावच्छिन्न प्रकारता पश्यतु पूर्वं समवाय सम्बन्धावच्छिन्न प्रकारता आसीत् इदानीम् आधेयता सम्बन्धावच्छिन्न प्रकारता तर्हि आधेयता सम्बन्धावच्छिन्न प्रकारता निरूपित
धर्मितावच्छेदकता संबंधेन शाब्दबोधे कर्मत्वत्वादि भेदस्य हेतुत्वान्तरकल्पनम् अनादेयम् इति अग्रिमेण सह अन्वयः। इदं गृहीतम्? आमाम्। आम्। घटो न घटः इति प्रयोगः। पूर्वं घटो घट इति आसीत्, इदानीं घटो न घटः, नै घटितं वाक्यम्। तर्हि घटो न घट इत्याद्यनुमितेः शाब्दबोधस्य च वारणाय घटत्वावच्छिन्न भेदप्रकारता निरूपित धर्मितावच्छेदकता संबंधेन अनुमितौ शाब्दबोधे घटत्वादिभेदस्य हेतुत्वान्तरकल्पनम् अनादेयम्। अत्र घटत्वावच्छिन्ने घटत्वावच्छिन्नस्य भेदः प्रकारविधेया भासते। गृहीतमिदं घटो न घट इति वाक्यम्। घटः पटो न, इदं पठितं खलु अस्माभिः। घटः पटो न इति वाक्यं पठितं खलु पूर्वम्। आम्। किं बोध्यते तत्र? घटत्वावच्छिन्नस्य पटत्वावच्छिन्ने भेदः। एवमेव घटः घटो न इति वाक्यम्। आम्। तर्हि अत्र किं भवेत्? घटत्वावच्छिन्नस्य घटत्वावच्छिन्ने भेदः। न घटत्वावच्छिन्ने घटत्वावच्छिन्न प्रतियोगिताक भेदः अत्र बोध्येत। तादृश भेदबोधैषया घटो न घटः इति वाक्यं प्रयुक्तम्। गृहीतम्? आम्। आमाम्। आम्। तर्हि एतादृश अनुमितिरपि न जायते, शाब्दबोधोऽपि न जायते। घटो न घटः इत्याद्यनुमितेः शाब्दबोधस्य च वारणाय घटत्वावच्छिन्न भेद प्रकारता, घटत्वावच्छिन्न प्रतियोगिताकाया भेदः भेदनिष्ठ प्रकारता निरूपित धर्मितावच्छेदकता संबंधेन अनुमितौ शाब्दबोधे च घटत्वादिभेदस्य हेतुत्वान्तरकल्पनम् अनादेयम्। तर्हि अत्रापि भवता पूर्वोक्तरीत्या पृथक्कार्यकारणभावः कल्पनीयः भवति। आमाम्। वस्तुतस्तु इति कल्परीत्या तु चिन्तयामश्चेत् तद्धर्मान्यवृत्तिविषयता संबंधेन शाब्दोद्धित्वावच्छिन्नं प्रति तद्धर्मभेदः कारणम् इत्युक्तौ तद्धर्मपदेन घटत्वस्य ग्रहणे तद्धर्मान्यवृत्तिविषयता घटत्वनिष्ठविषयता न भवति। तद्धर्मान्यः घटत्वरूपधर्मो न भवति। आम्। आमाम्। तद्धर्मान्यवृत्तिविषयता संबंधेन घटत्वे धर्मितावच्छेदकरूपे घटत्वे शाब्दबोधः ज्ञानं न जायते। तद्धर्मान्यवृत्तिविषयता संबंधेन ज्ञानमत्र न जायते इति कृत्वा ज्ञानो अत्र तद्धर्मभेदो नास्ति इति कृत्वा अत्र शाब्दबोधो न भवति। व्याप्यधर्मावच्छिन्ने जननीये व्यापकधर्मावच्छिन्नजनकसामग्री अपेक्षते। व्यापकधर्मावच्छिन्नजनकसामग्री घटत्वभेदः, स च घटत्वभेदः अत्र घटत्वे नास्ति, अतः अत्र शाब्दबोधः न जायते। इदं स्पष्टमस्ति? आम्। आम्। अग्रे गच्छामः। घटो न घटः इत्याद्यनुमितेः शाब्दबोधस्य च वारणाय घटत्वावच्छिन्न भेदप्रकारता निरूपित
धर्मितावच्छेदकता संबंधेन अनुमितौ शाब्दबोधे च घटत्वादिभेदस्य हेतुत्वान्तरकल्पनम् अनादेयमेव तद्धर्मभेदस्य एककारणतया एव सकल अतिप्रसंगवारण संभवात् एकमेव कार्यकारणमादाय केवलं तद्धर्मभेदः स्वीकर्तव्यः तद्धर्मभेदस्य एककारणतयैव सकल अतिप्रसंगवारण संभवात् इति कृतं पल्लवितेन गृहीतम् आम् नाम एकमेव कार्यकारणभावः आम् ग्राह्यः आमां कल्पनीयः एकेनैव सर्वत्र वारणं सम्भवति आम् रुचिरं प्रकरणम् अस्ति खलु भवतां कृते नूतनम् आसीत् इति कृत्वा ईषत् क्लिष्टम् अभात् किन्तु प्रकरणम् अत्यन्तं समीचीनमस्ति सर्वैः गृहीतम् आमाम् आम् गृहीतम् तर्हि अभेदान्वयबोधश्च विरूपोपस्थितयोः इति प्रभृति आरभ्य अस्माभिः एतावत्पर्यन्तम् अद्य आगतम् आम् इतः परं भेदान्वयबोधविषये चर्चा करिष्यते शनैः शनैः राजपुरुषवादे इतः परं प्रविश्यते आचार्य अस्माकं पाठ्यक्रमे एतावत्पर्यन्तमेव अस्ति सम्यक् मया न ज्ञायते मया चिन्तितं प्रथमकारकं सर्वं स्यात् पाठ्यक्रमे एतावत्पर्यन्तमेव अस्ति यदि भवतां समीपे कालः स्यात् तर्हि एकवारम् अभेदपदार्थः भवद्भिः वक्तुं शक्यते तादात्म्यं विशेषण विभक्तेः अर्थः अभेदः एवम् अभेदस्तादात्म्यं स च क्वचित् तत्र मध्ये पेराग्राफ् द्वयम् अस्ति तत्र किञ्चित् क्लेशः अस्ति कियत् प्रवृत्तिः कियत्पर्यन्तम् एकवारं भवन्तः सूचयन्ति वक्ष्यामि क्षणमेकं वदामि यतोहि स्वपर्यन्तमेव भवतां वर्गाः सन्ति आमां तर्हि सत्यम् अभेदो यदि भेदत्वावच्छिन्नाभावः तदा अप्रसिद्धिः एवमेवम् यदि भेदप्रतियोगिका भावः तदा नीलं जलम् इति वाक्यस्य प्रामाण्यापत्तिः अथैतन्मते भेदो इति भेदत्वावच्छिन्नाभावः आम् इतः प्रभृति वा नाम पङ्क्ति एव पाठनीया अस्ति इति न अभेदः अत्र किं वक्तुम् इच्छति कथम् इच्छति इति सामान्यभाषणरूपेण अपि वक्तुं शक्यते सामान्यभाषणरूपेण तथापि पङ्क्त्यर्थं मनादाय कथं गच्छामि तर्हि पङ्क्त्यर्थं वदन्तु एवम् इदं दिनद्वयाभ्यन्तरे समाप्येत वा श्वपर्यन्तमेति वर्गः तर्हि समाप्येत यदि भेदत्वावच्छिन्न भावः तद् ज्ञायते प्रथमः पक्षः द्वितीयः पक्षः तृतीयः पक्षः तत्पर्यन्तम् अनुक्त्वा ततः परम् उच्यते चेत् भविष्यति इदानीं किञ्चित् आरभामहे कियत्पर्यन्तं भवति पश्यामः अथैतन्मते अभेदो यदि भेदत्वावच्छिन्ना भावः यदि च भेदप्रतियोगिका तदा अप्रसिद्धिः कुतः भेदत्वं भेदः केवलान्वयी भेदत्वेन भेदः केवलान्वयी छात्रैः पुस्तकं लब्धं वा पेराग्राफ् लब्धं सही कथा पेज किञ्चित् वदतु न लभ्यम् अरे भोः अस्माभिः अधुनैव पूर्वं पठितमस्ति तदेव नाम उद्घाटनं अभेद एव वा विशेषण विभक्त्यर्थः अभेदस्य संसर्ग मर्यादया भानं तु
समासस्थले एव आमां ततः प्राप्तं परमेव अस्ति। प्राप्तं महोदय। पत्रसङ्ख्यां वदतु चेत् सः 47 आं प्राप्तं महोदय। प्राप्तं? आमां भेदत्वेन भेदः केवलान्वयी। क्षणमेकम्। भेदत्वेन भेदः केवलान्वयी। अतः नीलो घटः इत्यत्र भेद अभेदः बोध्यते खलु। विशेषणविभक्त्या अभेदः उपस्थाप्यते। सः अभेदः प्रकारविधया भासते इति विषयः अस्ति। तर्हि अत्र अभेदः किं रूपः नाम भवता किं कर्तव्यमस्ति नीलपदार्थस्य अभेदे अन्वयः कर्तव्यः अभेदस्य घटे अन्वयः कर्तव्यः तर्हि सः अभेदः इति भेदत्वावच्छिन्ना भावः भेदो नास्ति इत्यभावः तर्हि भेदत्वेन भेदः केवलान्वयी सर्वत्र कश्चित् भेदः अस्ति एव अतः भेदो नास्ति इत्यभावः न लभ्यते गृहीतम् यथा वाच्यत्वावच्छिन्न प्रतियोगिता का भावः अप्रसिद्धः तद्वदेव भेदत्वावच्छिन्न प्रतियोगिता का भावोऽपि अप्रसिद्धः तदा अत्र शाब्दबोधो न स्यात् पदार्थे अप्रसिद्धः गृहीतं सर्वैः आमां आम् यदि च भेदप्रतियोगिता अभावः तर्हि एवं कुर्मः भेदत्वावच्छिन्न प्रतियोगिता का अभावो न भेदनिष्ठप्रतियोगिता का अभावः तर्हि यः कश्चित् एकः भेदः ग्राह्यः तन्निष्ठप्रतियोगिता का अभावः इत्यपि स्वीकर्तुं शक्यते तदा अप्रसिद्धिर्नास्ति तदा प्रकृते कथं भवेत् इत्युक्तौ यः कश्चित् भेदः इत्युक्तौ नीलनिष्ठप्रतियोगिताकः भेदः नीलः घटः तर्हि नीलनिष्ठप्रतियोगिताकाया भेदः तस्य अभावः घटे वर्तते नीलस्य घटस्य च भेदो नास्ति अतः नीलनिष्ठप्रतियोगिताको यो भेदः पीते वर्तते तस्य अभावः घटे वर्तते गृहीतम् आमाम् आम् तर्हि अप्रसिद्धिर्नास्ति अन्वयः सम्भवति यदि च भेदप्रतियोगिको अभावः तदा नीलं जलम् इत्यादि वाक्यस्यापि प्रामाण्यापत्तिः इति एवं स्यात् तर्हि यथा नीलो घट इति वाक्यं प्रमाणम् एवं नीलं जलम् इति वाक्यमपि प्रमाणं स्यात् जले नीलरूपं न भवति जले श्वेतरूपं भवति अतः नीलं जलम् इति वाक्यं न प्रमाणम् नाम अभेदेन नाम नीलरूपविशिष्टस्य समवायसम्बन्धेन नीलरूपविशिष्टस्य अभेदसम्बन्धावगाही बोधः जले अन्वयावगाही बोधः सः भ्रमः इति उच्यते न प्रमा गृहीतं छात्रैः आमाम् तर्हि अत्र नीलं जलम् इति वाक्यस्य प्रामाण्यापत्तिः उच्यते कुतः प्रामाण्यापत्तिः नीलनिष्ठ प्रतियोगिताकभेदः पीते वर्तते तस्य अभावः जले वर्तते अतः अस्य वाक्यस्यापि प्रामाण्यापत्तिः यदि च भेदप्रतियोगिको अभावः तर्हि नीलं जलम् इत्यादि वाक्यस्यापि प्रामाण्यापत्तिः स्यात् इदं गृहीतम् आमाम् आम् महोदय जले तस्य उपपत्तिम् अग्रे वक्ष्यति जले द्वित्वादिना नीलभेदाद्यभावस्य सत्त्वात् भोः जले नीलनिष्ठप्रतियोगिताक अस्माभिः कथम् उक्तं नीलनिष्ठप्रतियोगिताकभेदः अन्यत्र वर्तते तस्य अभावः जले इदं कथं नीलनिष्ठप्रतियोगिताकभेदः जलेपि वर्तते जलं तु नीलं न भवति जलं तु श्वेतं भवति इत्युक्तौ
नीलनिष्ठ प्रतियोगिता को यो भेदः तस्य द्वित्वावच्छिन्न प्रतियोगिता का अभावः। तादृश भेदाभावः जले वर्तते, उभयाभावः। द्वित्वावच्छिन्न प्रतियोगिता का जले द्वित्वादिना नीलभेदाद्य भावस्य सत्वात्। इदं गृहीतम्। उभयाभावस्य स्वरूपम् एकवारं कथयतु। एवमस्ति। भवता कस्य अभावः वक्तव्यः? नीलनिष्ठ प्रतियोगिता का भेदस्य अभावः वक्तव्यः। तर्हि सः एकं भेदं गृहीत्वा अपरञ्च पदार्थान्तरं गृहीत्वा जलत्वं गृह्णातु। जलत्वं तु तत्र अस्ति, अन्यत् किञ्चित् स्वीकरोतु। किमस्ति? पटत्वं गृह्णातु। नीलभेद पट एतद् उभयन्नास्ति इत्यभावः। जल आवृत्तिः धर्मः। नीलभेदः जले वर्तते। जल आवृत्ति एकः पदार्थः ग्राह्यः उभयाभावस्य प्रतियोगी। अतः नीलभेद जल नीलभेद तेजस्त्वं स्वीकरोतु इतोपि सम्यक्। नीलभेद तेजस्त्व एतद् उभयन्नास्ति इत्यभावः। जले अस्ति। अतः एतादृश अभावस्य भेदाभावः अभेदः स च जले वर्तते इति कृत्वा नीलं जलमिति वाक्यस्यापि प्रामाण्यापत्तिः स्यात्। गृहीतम्? आमां गृहीतम्। नीलभेदत्वावच्छिन्नाभावस्य विभक्त्यर्थत्वे नीलादिपदार्थ अनन्वय प्रसंगः इति एवं स्वीक्रियते। उभयाभावः वारणीयः। तर्हि किं कर्तव्यम्? भेदनिष्ठ प्रतियोगितायां भेदनिष्ठा प्रतियोगिता का प्रतियोगिता? अभाव निरूपित प्रतियोगिता। क्या भैया? न ज्ञातम् इदम्। अहं वदामि, पश्यतु। जलं जले कश्चित् अभावः अस्ति। एकत्र यत्र समन्वयो भवति तत्र अहं दर्शयामि। नीलो घट इत्यत्र घटः, घटे अभावः, अभावस्य प्रतियोगी भेदः। भेदस्य प्रतियोगी नीलपदार्थः। इदं गृहीतम्? आमां। नीलभेदस्य अभावः घटे खलु? आमां घटे। तर्हि कथं विशेषणविशिष्टभावपन्ना पदार्थाः भवन्ति? सर्वतोऽपि अधस्तात् घटः, तदुपरि अभावः, तदुपरि विशेषणभावापन्नो भवति भेदः, तदुपरि विशेषणतापन्नं भवति नीलपदार्थः। एवमेव प्रकृते जलम्, अभावः, भेदः एवं नीलपदार्थः। भवता जले या विद्यमान अभावः सः कीदृशः गृहीतः? उभयाभावः, द्वित्वावच्छिन्न प्रतियोगिता का अभावः गृहीतः। सः अभावः भवता वारणीयः। तर्हि भवता किं क्रियते? यथा वह्निघटे एतद् उभयाभावः वारणीयः। तर्हि भवान् किं करोति? प्रतियोगितायां वह्नित्वावच्छिन्नत्वं निवेशयति। सर्वते वह्निघटे तदुभयन्नास्ति इत्यभावः लभ्यते। तर्हि अभावस्य प्रतियोगी वह्निः स्यात्, अप्रतियोगी न स्यात्। अतः भवान् किं कुर्यात्? वह्नित्वावच्छिन्नत्वं निवेशयेत्। तद्वदेव अत्र भेदस्य उभयाभावः द्वित्वावच्छिन्न प्रतियोगिता का अभावः गृहीतः, तेन दोषः आपन्नः। अतः किं क्रियते? भेदत्वावच्छिन्नत्वं भेदनिष्ठ प्रतियोगितायां निवेश्यते। तर्हि सः भेदः कः गृहीतः? नीलभेदः। नीलभेदत्वावच्छिन्न प्रतियोगिता का अभावः जले इति वक्तव्यम्। तर्हि नीलभेदत्वावच्छिन्न प्रतियोगिता का अभावस्तु जले नास्ति। नीलभेद एव अस्ति जले। एवं खलु? जले नीलभेद नास्ति इति प्रतीतिर्न जायते। अतः भेदत्वावच्छिन्न प्रतियोगिता का अभावः नास्ति। एवं रीत्या अयं दोषः यदि वार्यते, नीलं जलमिति वाक्यस्य प्रामाण्यपत्र वार्येते,
तर्हि विभक्त्यर्थत्वे नीलादिपदार्थ अनन्वयप्रसङ्गः नीलपदार्थस्य अन्वयो न स्यात् कुतो न स्यात् इत्युक्तौ नीलभेदत्वावच्छिन्नप्रतियोगिता का अभावः नीलपदार्थस्य भेदे अन्वयः क्षम्यताम् नीलपदार्थ अन्वयप्रसङ्गः एवमस्ति भोः एवं जातमस्ति विभक्त्यर्थः इदानीं नीलभेदत्वावच्छिन्नप्रतियोगिता का अभावः तर्हि इतोपि भवतां सः प्रकृत्यर्थः अवशिष्ट एव अस्ति अयं विभक्त्यर्थः एतादृशः आगतः नीलभेदत्वावच्छिन्नप्रतियोगिता का अभावः तर्हि तस्मिन् प्रत्ययार्थे प्रकृत्यर्थस्य नीलत्वविशिष्टस्य भेदे अन्वयः न भवेत् नाम भवता कथं कर्तव्यं प्रकृत्यर्थस्य भेदे अन्वयः भेदस्य अभावे अन्वयः अभावस्य जले अन्वयः अथवा प्रत्ययार्थः भेदाभावः तत्र एकदेशे भेदे प्रकृत्यर्थस्य नीलत्वविशिष्टस्य अन्वयः कर्तव्यः अयम् अन्वयः बाधितो भवति प्रत्ययार्थे प्रकृत्यर्थस्य अन्वयः बाधितः यतोहि नीलत्वविशिष्टस्य नीलस्य पुनः प्रतियोगितासम्बन्धेन नीलविशिष्टे अन्वयो न भवति भवता उक्तं विभक्त्यर्थः कः नीलभेदत्वावच्छिन्नप्रतियोगिता का अभावः तर्हि तत्र प्रतियोगितासम्बन्धेन नीलपदार्थस्य अन्वयः पूर्वं जातः अस्ति तस्य नाम प्रतियोगितासम्बन्धेन नीलविशिष्टे पुनः प्रतियोगितासम्बन्धेन नीलविशिष्टस्य अन्वयो न भवति अतः भेदादिपदार्थ गृहीतम् आं गृहीतम् न च भेदप्रतियोगिक अभावः एव विभक्त्यर्थः समयः जातः अग्रे पठामः न च भेदप्रतियोगिक अभावः एव विभक्त्यर्थः एवं स्वीकुर्मः नीलभेदत्वावच्छिन्नप्रतियोगिता का अभावः विभक्त्यर्थो न किन्तु भेदप्रतियोगिक अभावे विभक्त्यर्थः नीलपदार्थः त्यक्तः इदं सर्वं समभिव्याहारबलात् भासते विभक्त्यर्थः पूर्वं नीलभेदत्वावच्छिन्नप्रतियोगिता का अभावः गृहीतः अतः अनन्वयप्रसङ्गः आपन्नः इदानीं तु किं क्रियते भेदत्वावच्छिन्नप्रतियोगिता का अभावः एव विभक्त्यर्थः तत्र नीलपदार्थस्य प्रकृत्यर्थस्य प्रतियोगितासम्बन्धेन भेदे अन्वयः अतः मिलित्वा तादृशेव अभावः लभ्यते नीलभेदत्वावच्छिन्नप्रतियोगिता का अभावः लभ्यते इदं गृहीतम् आम् विभक्त्यर्थ भेदत्वावच्छिन्न प्रतियोगिता का भावः इति भेदत्वावच्छिन्न न भेदप्रतियोगिका भावः यथा नयर्थः सामान्यतः अस्माभिः किं स्वीक्रियते भेदः किन्तु पटो न इति यदा वाक्यं प्रयुज्यते
तदा पटपद समभिव्याहार बलात् पटत्वावच्छिन्न प्रतियोगिता का भेदा बोध्यते न वा? आम् पटो न इत्यत्र पटत्वावच्छिन्न प्रतियोगिता का अभावः बोध्यते। किं तावता नयर्थः पटत्वावच्छिन्न प्रतियोगिता का अभावो वा? न न, नयर्थस्सु अभावः। पटपद समभिव्याहार आम् बलात् पटत्वावच्छिन्न प्रतियोगिता अभावः बोध्यते। एवमेव प्रकृतेऽपि नय किं विभक्त्यर्थः नीलं नीलं जलम् इत्यत्र विभक्त्यर्थः नीलपदोत्तर विभक्त्यर्थः भेदत्वावच्छिन्न भेदप्रतियोगिका अभावः एव। नीलपद समभिव्याहार बलात् नीलभेदत्वावच्छिन्न प्रतियोगिता का अभावः बोध्यते इदं स्वीक्रियते। आम् आम् इदानीं पूर्वोक्त दोषो नास्ति। आम् न च भेद प्रतियोगिक अभावः एव विभक्त्यर्थः नीलपदसमभिव्याहारात् नीलभेदत्वावच्छिन्नाभावः प्रतीयते इति वाक्यम्। पदार्थद्वये संसर्गस्यैव आकाङ्क्षा नियम्यत्वात् नीलभेदत्वावच्छिन्न प्रतियोगितान्तरभावेण वृत्तिं विना भेदरूप पदार्थतावच्छेदकस्य अभावे तादृशसम्बन्धेन भाना संभवात्। एवं यत्र पदार्थ कथं भवति सम्बन्धः आकाङ्क्षाभास्य भवति। पदार्थद्वय सम्बन्धः आकाङ्क्षया भास्यते। इदं भवता ज्ञायते सर्वैः? आम् महोदय न श्रुतं, पुनः एकवारं दृष्टिः भवति अत्र न श्रूयते। पदार्थद्वय सम्बन्धः आकाङ्क्षाबलात् भासते, नाम तस्य पूर्वं पदेन उपस्थितिर्न भवति। आकाङ्क्षाबलादेव तस्य शाब्दबोधे भानम्। घटमानय इति उक्तं चेत् घटपदेन घट उपस्थाप्यते, हम पदेन कर्मत्वम् उपस्थाप्यते, आनयपदेन आनयनम् उपस्थाप्यते। एतेषां सम्बन्धस्य वाचकं पदं नास्ति। घटस्य कर्मत्वेन सह आधेयता सम्बन्धश्चेत् तत्र आधेयता सम्बन्धवाचकं पदं नास्ति। तथापि घटपदार्थस्य कर्मत्वपदार्थेन सह आधेयता सम्बन्धः शाब्दबोधे भासते। इदं गृहीतम्? आम् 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 न प्रथमं यद् उक्तमासीत् एकपदार्थे अपरपदार्थस्य संसर्गमर्यादया भासते तदेव खलु? संसर्गमर्यादया भासते, स च आकाङ्क्षाबलात् भासते। तस्य प्रयोजिका भवति आकाङ्क्षा। यस्य पदार्थस्य येन पदार्थेन सह अन्वयबोधे आकाङ्क्षा भवति, तादृश आकाङ्क्षाबलात् तयोः पदार्थयोः सम्बन्धः भासते। यः योग्यः सम्बन्धः सः भासते। आम् तर्हि पदार्थद्वय संसर्गस्यैव आकाङ्क्षा भवतां नियम्यत्वम्। कालः सम्पन्नः अस्ति, अद्य वयम् अत्रैव विरमामः। आमाम्, इतोपि पाठत्रयम् अवशिष्टं मम। स्थापयामि। अत्रैव विरमामः, यतोहि कालः सम्पन्नः अस्ति। नमस्कारः। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतार